गायत्रीस्तोत्रम् नमस्ते देवी गायत्री सावित्री त्रिपदेक्षरी अजरे अमरे मातः त्राहि मां भवसागरात् नमस्ते सूर्यसङ्काशे सूर्यसावित्रिकोमले ब्रह्मविद्ये महाविद्ये वेदमातर्नमोऽस्तु ते व्यापिनी ब्रह्मचारिणी नित्यानन्दे महामाये परेशानि नमोऽस्तु ते त्वं ब्रह्म त्वं हरिः साक्षाद्रुत्रस्त्वमिन्द्रदेवता मित्रस्त्वं वर्णस्त्वं च त्वमग्निरश्विनौ भगः पूषार्य मामरुत्वांश्च ऋषयोऽपि मुनीश्वराः पितरो नागयक्षांश्च गन्धर्वाप्सरसां गणाः रक्षो भूतपिशाचाश्च त्वमेव परमेश्वरी ऋग्यजुस्सामवेदाश्च अथर्वाङ्गिरसानि च त्वमेव पञ्चभूतानि तत्त्वानि जगदीश्वरी ब्राह्मी सरस्वती सन्ध्या तुरीया त्वं महेश्वरी त्वमेव सर्वशास्त्राणि त्वमेव सर्वसंहिताः पुराणानि च तन्त्राणि महागममतानि च तत्सत् ब्रह्मस्वरूपा त्वं किञ्चित् सदसदात्मिका गायत्री नमस्ते मातरम्बिके चन्द्रे कलात्मिके नित्ये कालरात्रिस्वधेश्वरे स्वाहाकारेऽग्निवक्त्रे त्वां नमामि जगदीश्वरी नमो नमस्ते गायत्री सावित्री त्वां नमाम्यहं सरस्वती नमस्तुभ्यं तुरीये ब्रह्मरूपिणी अपराधसहस्राणि त्वसत्कर्मशतानि च मत्तो जातानि देवेशी त्वं क्षमस्व दिने दिने इति श्रीवसिष्ठसंहितोक्तं श्रीगायत्रीस्तोत्रं सम्पूर्णम्